रेवत्यधिकरणम् इदानीं वक्तव्यं वर्तते। त्रिवृत् अग्निष्टुत् अग्निष्टोमः इत्यनेन विहितस्य अग्निष्टुद्यागस्य फलसम्बन्धे तस्य वायव्यासु एकविंशम् अग्निष्टोमसामकृत्वा ब्रह्मवर्चसकामो हि एतेन यजेत इत्यनेन कृते पश्चात् आम्नातम् एतस्यैव रेवतेषु वारवन्तीयमग्निष्टोमसामकृत्वा पशुकामो ह्येतेन यजेत इति। अत्र उपोद्घातरूपेण किञ्चित् वदामि। अस्मिन् अधिकरणे पूर्वपक्ष निरूपणात् पूर्वं ज्ञातव्य अंशः कः इति चेत् एतानि वाक्यानि यानि पठितानि तत्र वर्तमानानां पदानां प्रथमतः अर्थः ज्ञातव्यः। तदानीमेव इदं बृहदधिकरणम् अस्माभिः उपपादयितुं शक्यते। त्रिवृत् अग्निष्टुत् अग्निष्टोमः तस्य वायव्यासु ऋक्षु एकविंशम् अग्निष्टोमसामकृत्वा ब्रह्मवर्चसकामो यजेत इति वाक्यम्। इति एकं वाक्यं मन्यताम्। एतस्यैव रेवतीषु वारवन्तीयमग्निष्टोमसामकृत्वा पशुकामो हि एतेन यजेत इति अपरं वाक्यम्। प्रथमवाक्यसन्निधौ इदं द्वितीयं वाक्यं श्रूयते। अर्थः कः इति चेत् ज्योतिष्टोमे 7 संस्थाः सन्ति। तत्र प्रथमसंस्थायाः नाम अग्निष्टोम इति। अग्निष्टोमः इति सोमयागस्यैव नाम। तस्य अग्निष्टोमस्य विकृतिः अग्निष्टुत्। अग्निष्टोमस्तु 5 दिनसाध्यः, अग्निष्टुद्यागस्तु 1 दिनसाध्यः। ज्योतिष्टोमस्तु 5 दिनेषु कर्तव्यः यागः। अग्निष्टुत् 1 दिनसाध्यः यागः। इदानीं ज्ञातं वा? त्रिवृत् अग्निष्टुत् अग्निष्टोमः इत्यस्ति। तत्र अग्निष्टुत् शब्देन अग्निष्टोम विकृतिः उच्यते। परन्तु पदद्वयम् अन्यद् वर्तते। तत्र अग्निष्टोमः इति एकं पदम्, त्रिवृत् इति पदम्। अनयोः पदयोः कः अर्थः चेत् अयम् अग्निष्टुद्यागः त्रिवृत् स्तोमयुक्तः वर्तते। त्रिवृत् इति स्तोत्रीया वृद्गत नवत्वसंख्या। त्रिवृत् इति स्तोत्रीया याः ऋचः सन्ति तासां या नवत्वसंख्या वर्तते सा नवत्वसंख्या अत्र त्रिवृत् इति उच्यते। सा नवत्वसंख्या कुत्र निविशते इति चेत् पृष्ठस्तोत्रम् इति स्तोत्रमस्ति। 6 पृष्ठानि इति वदन्ति। पृष्ठस्तोत्रम् इति स्तोत्रमस्ति। तस्मिन् स्तोत्रे इयं त्रिवृत्वसंख्या निविशते। त्रिवृत् स्तोमः भवति। वेदः वदति त्रिवृत् स्तोमो भवति इति। तत्र त्रिवृत् स्तोमः
पृष्ठस्तोत्रे भवति। स्तोत्रं गुणिनिष्ठ गुणाभिधानम्। स्तोत्रं प्रगीत मंत्र साध्य गुणिनिष्ठ गुणाभिधानम्। स्तोत्रम् इत्युक्तौ तत्र साम भवति। साम भवति चेत् ऋचः भवन्ति। साम्नाम् आधाराः ऋचः। ऋचि अध्यूढं सामगीयते। तथा च तत्र ऋचां नवत्व संख्या भवति चेत् त्रिवृत् स्तोमः भवति। एवञ्च त्रिवृत् स्तोम युक्त पृष्ठस्तोत्रकत्वम् अग्निष्टुद्यागे अस्तीति अग्निष्टुद्यागः त्रिवृत् इत्युच्यते। आचार्य तर्हि त्रिवृत् इति अन्यत् नामधेयं वा तस्य? त्रिवृत् इति उच्यते तावदेव। उच्यते नामधेयम् इति न। नाम तु अग्निष्टुद् इत्येव नाम। तत्र व्याकरणसूत्रमेकमस्ति। तत्र अग्नेः स्तुत् स्तुत् स्तोम सोम शब्दाः यदि परतः भवन्ति तत्र शब्दं भवति। अग्नेः स्तुत् स्तुत् स्तोम सोमाः इति सूत्रमिति मन्ये। अग्निष्टुत् अग्निष्टोम अग्निशोमौ। अत्र सर्वत्रापि षत्वं भवति। पश्यन्तु, इदम् एकम्। तत्र त्रिवृत् स्तोमक पृष्ठस्तोत्र युक्तत्वात् अग्निष्टुत् त्रिवृत् इति कथितः यागः। ज्ञातं वा? एकः अंशः ज्ञातः। द्वितीयः अंशः वर्तते अग्निष्टोमः इति। अग्निष्टुद्यागं श्रुतिः अग्निष्टोम इति वदति। कथम् इति चेत् सप्तसु सोमयागेषु तत्र प्रथमः सोमयागः अग्निष्टोम संस्थाकः। संस्था नाम समाप्तिः। अग्निष्टोमेन समाप्यमानः वर्तते इति कृत्वा अस्य सोमयागस्य अग्निष्टोमः इति नाम। अग्निष्टोम इत्यस्य कोऽर्थः? अग्निष्टोमेन समाप्यमानत्वात् अयं सोमयागः अग्निष्टोम इत्युच्यते। इदं तु ज्ञायते। अग्निष्टोम शब्दस्य कोऽर्थः इति चेत् तत्र प्रकृतियागे ज्योतिष्टोमयागे त्रीणि सवनानि सन्ति। प्रातः सवनं, माध्यन्दिनसवनं, तृतीयसवनं। प्रातः सवने बहिष्पवमानस्तोत्रं भवति। माध्यन्दिनसवने माध्यन्दिन पवमानं स्तोत्रं भवति। तृतीयसवने आर्भव पवमानं स्तोत्रं वर्तते। तत्र आर्भव पवमान स्तोत्रं यदस्ति, आर्भव पवमान अनन्तरं यज्ञायज्ञीयम् इति सामगीयते। यज्ञायज्ञीयम् इति सामगीयते। तस्य साम्नः अग्निष्टोम साम इति नाम। तेन साम्ना अग्निष्टोमयागः समाप्यते इति कृत्वा तस्यैव साम्नः यज्ञायज्ञीय साम्नः अग्निष्टोम साम इति नाम। अग्निष्टोम साम नाम अग्निष्टोम साम शब्देन यज्ञायज्ञीय साम एव उच्यते। यज्ञायज्ञावो अग्नयः इति
ज्योतिष्टोमे आग्नेयः ऋचः पठिताः। अग्नेयः इत्यस्ति किल, आग्नेयः ऋचः पठिताः। तर्हि यज्ञायज्ञसाम कदा उपयुज्यते? यज्ञायज्ञसामैव अग्निष्टोमसाम, यज्ञायज्ञसामैव तत्र उपयुज्यते। अग्निष्टोमयागे अन्ते आर्भव तृतीय सवने आर्भव पावान अनन्तरं यज्ञायज्ञसामैव उपयुज्यते। इदं साम अग्निष्टोमयागे समापकं वर्तते। नाम अनेन साम्ना अग्निष्टोमयागः समाप्यते। अनेन यागेन अनेन साम्ना अग्निष्टोमयागः समाप्यते। अतः अस्य यागस्य अस्य साम्नः अग्निष्टोमसाम इति नाम। परन्तु साम यज्ञायज्ञसाम इव। इदानीं यज्ञायज्ञावो अग्नयः इति आग्नेयीषु ऋक्षु इदं साम गीतं। कुत्र गीतं? प्रकृतौ गीतं। प्रकृतौ नाम ज्योतिष्टोमयागे पञ्चदिनसाध्ये गीतम्। परन्तु अग्निष्टुयागः एकदिनसाध्यः। सः यागः ब्रह्मवर्चसकामेन क्रियमाणः वर्तते। कश्चित् ब्रह्मवर्चसम् इच्छति, सः अग्निष्टुयागं करोति। तदानीं प्रकृतिका अग्निष्टोमयागः। तत्र यागे अन्तिम साम किं साम? यज्ञायज्ञसाम। यज्ञायज्ञसाम तत्साम अत्रापि तेन गातव्यम्। प्रकृतिवत् विकृतिः कर्तव्या। अग्निष्टुयागेऽपि अन्तिमसाम किं भवति? यज्ञायज्ञमेव भवति, अग्निष्टोमसामैव भवति। परन्तु तत्र ऋचः काः? आग्नेयः। अत्र ऋचः काः? अत्र वायव्याः ऋचः। तदेव लिखितमस्ति वायव्यासु ऋक्षु इति। वायव्यासु ऋक्षु पूर्वम् आग्नेयीषु ऋक्षु तद् गानं कृतम्। यज्ञायज्ञसाम गानं कृतम् प्रकृतौ। विकृतौ तु वायव्य ऋक्षु वायुदेवताक ऋक्षु तत्सामगानं कर्तव्यम्। तत्र प्रकृतौ 21 स्तोमाः सन्ति। तदेव अत्रापि वदति वायुव्यासु ऋक्षु 21 अग्निष्टोमसाम कृत्वा। ईषदपि भेदः नास्ति। अग्निष्टोमसाम अत्रापि आगच्छति, 21 स्तोमकत्वम् अत्रापि आगच्छति। परन्तु ऋचः भिन्नाः। पूर्वं तु आग्नेयः ऋचः, अत्र तु वायव्याः ऋचः इति भवति। एवं भवति। इतः परम् एतस्यैव रेवतीषु वारवन्तीयमग्निष्टोमसाम कृत्वा इति वाक्यान्तरं वर्तते। अयं तावत् अत्र वक्तव्यः अंशः। रेवतीर्न सधमाद इन्द्रे सन्तु तुयिवाजाः क्षुमन्तो याभिर्मदेम रेवागुं यद्रेवतस्तोता स्यात् त्वावतो मघोनः प्रेदु हरिवसुतस्य इति रेवत्यः ऋचः। रेवत्यः इत्यस्य व्याख्यानद्वयमस्ति। रेवती शब्द घटिताः इति एकं व्याख्यानं पार्थसारथिमिश्रैः कृतमस्ति शास्त्रदीपिकायाम्। रे इति पदम् अस्ति इति कृत्वा रेवत्यः ऋचः। परन्तु इमाः एव ऋचः। तत्र तु ऋग्द्वयमेव रेवतीर्न सधमाद इन्द्रे सन्तु तुयिवाजाः
इत्यत्र ऋग्द्वयमेव वर्तते। भवतु तत्र रेवतीषु ऋक्षु वारवन्तीयम् अग्निष्टोम साम कृत्वा पशुकामो ह्येतेन यजेत इत्यस्ति। यदि कश्चित् पशुकामः भवति सः किं कुर्यात्? अग्निष्टुद्यागं करोति किल? अग्निष्टुद्यागं करोति करणकाले रेवतीषु ऋक्षु वारवन्तीय सामगानं कुर्यात् इति। अत्र कश्चित् प्रश्नः। अयं पशुकामः सः रेवतीषु ऋक्षु वारवन्तीय साम्ना पशुफलं सम्पादयति। यागस्तु स एव अग्निष्टुद्याग एव। अत्र इदानीं विचारः क्रियते। इदं वाक्यं वर्तते किल? भोः इतः पूर्वम् अग्निष्टुत्यागे यज्ञ सामस्य कृते विचारः कृतः। इदानीं रेवती शब्दयुक्त ऋचः अग्निष्टुत्यागे कुत्र वर्तते, कदा आगच्छति इति ज्ञातुं शक्यते वा? तथा किमपि नास्ति। इदं तु वचनम्। इदं वचनम्। वचनम् इत्युक्तौ क्लेशः कोऽपि नास्ति। यथा वचनं प्रवर्तितम्। एतस्यैव रेवतीषु वारवन्तीयम् अग्निष्टोम साम कृत्वा पशुकामो हि एतेन यजेत इति वाक्यमस्ति। इदं वाक्यमस्ति। वाक्यं यथा वाक्यं किल प्रवर्तितव्यम्। वाक्ये किं वदति? रेवतीषु ऋक्षु वारवन्तीय सामक अग्निष्टोम स्तोत्रं कर्तव्यम्। अग्निष्टोम स्तोत्रं पूर्वं तावत् इदम् अग्निष्टोम स्तोत्रं कथं कृतम् इति चेत् अग्निष्टोम स्तोत्रं पूर्वं तावत् प्रकृतौ यज्ञावो आग्नेषु प्रकृतौ कृतं, विकृतौ तु वायव्यातिरिच्य कृतम्। एवं प्रकृतौ आग्नेषु ऋक्षु अग्निष्टोम स्तोत्रं सम्पादितम्। विकृतौ वायुव्यासु ऋक्षु इदं सम्पादितम्। परन्तु तदनन्तरमेव अत्र आम्नातमस्ति। एतस्यैव रेवतीषु वारवन्तीयम् अग्निष्टोम साम कृत्वा। एवं चेत् पूर्वाधिकरणे गुणकामाधिकरणे किमुक्तम्? अग्निहोत्रं जुहोति इति वाक्यम्। तत्र एकः अग्निहोत्रहोमः विहितः। दत्रेन्द्रियकामस्य जुह्यादिति वाक्येन होमान्तरं न विधीयते। दत्रेन्द्रियकामस्य जुह्यादिति वाक्येन होमान्तरं न विधीयते। तेन वाक्येन भावनान्तरं विधीयते। होमाश्रितेन दध्ना इन्द्रियं भावयेत् इति उच्यते। तत्र होमो न भिन्नः, प्रकृतहोमः एव, परन्तु भावना भिन्ना इत्युक्तम्। अत्र पूर्वपक्षी वदति एतस्यैव रेवतीषु वारवन्तीयम् अग्निष्टोम साम कृत्वा इत्यत्रापि भावनाभेद एव, न तु यागभेदः, अग्निष्टुद्याग एव इति पूर्वपक्षी मन्यते। अतः संगतिः पूर्वाधिकरण न्यायेन संगतिः।
अत्र पूर्वपक्षी एवं मन्यते रेवतीर्न सधमादः इति रेवतीषु ऋक्षु वारवन्तीय साम कृत्वा इत्यस्ति किल एकैकस्य साम्नः यूनि ऋक् काचित् वर्तते तत्र यूनि ऋक् वर्तते उत्तरा ऋक् द्वयं वर्तते मया इदं पूर्वम् उक्तमिति मन्ये पुनः वदामि तत्र अभित्वा शूरनो नुमो दुग्धा इव धेनवः इति रथंतर साम्नः यूनि ऋक् इदं साम अस्यां मृचि गातव्यम् अनन्तरम् उत्तरा इति कश्चित् ग्रन्थः तस्मिन् ग्रन्थे ऋग्द्वयं पठितम् तत्रापि इदमेव रथान्तरं साम गातव्यम् यद् योन्यां गायति तत् उत्तरयोः गायति इति अतिदेशात् अयम् एकः विषयः तद्वत् वारवन्तीयम् इति साम अश्वं नत्वा वारवन्तम् इति ऋक् अश्वं नत्वा वारवन्तम् इति ऋक् अत एव अस्य साम्नः वारवन्तीयम् इति नाम तस्मिन् ऋग्विशेषे उत्पन्नम् इदं साम अनन्तरम् उत्तरयोरपि इदं साम गीयते परन्तु रेवतीषु वारवन्तीयम् इति वचनबलात् अश्वं नत्वा इति ऋचः बाधः न केवलं तद्ऋचः उत्तरयोः ऋचोरपि बाधः यत्र वारवन्तीयं साम पठनीयं तयोः ऋचोः अपि बाधः तासां स्थाने रेवतीर्नः इति रेवत्याः ऋचः आगतः इति विषयः तर्हि तथा च किमत्र उच्यते इति चेत् रेवती ऋक् अधिकरणक वारवन्तीय सामक अग्निष्टोम स्तोत्र भावना रेवतीषु वारवन्तीयम् अग्निष्टोम साम कृत्वा इत्यत्र त्वा प्रत्ययेन भावना उच्यते रेवती ऋगधिकरणकम् वारवन्तीय साम तादृश सामक अग्निष्टोम स्तोत्र भावनात्तर कालम् पशुकामो हि एतेन यजेत तदुत्तर काल विशिष्टा याग भावना पश्वर्थं विधीयते इति अत्र लभ्यते कृत्वा पशुकामो हि एतेन यजेत पश्वर्थं याग भावना विधीयते सा याग भावना रेवती ऋगधिकरणक साम वारवन्तीय साम क अग्निष्टोम स्तोत्र भावनोत्तर काल विशिष्टा इति आपाततः लभ्यते इदानीं विचारः इदम् अधिकरणं कठिनम् अधिकरणं यत्र कुत्रापि मध्ये शङ्का स्यात् पृच्छन्तु अहम् उक्त्वैव गच्छामि तत्र पूर्वपक्षद्वयमस्ति पूर्वपक्षी वदति राजसूयन्यायः अत्र प्रवर्तते इति राजसूयेन स्वराज्यकामो यजेत इति वाक्यम् अयं न्यायः अग्रे आगमिष्यति तथापि सामान्यतः ज्ञातव्यः अयम् अंशः अन्यथा पङ्क्त्यर्थः न गच्छति राजसूयन्यायेन किं लभ्यते इति चेत् स्वकारक विशिष्ट अग्निष्टोम तत्र राजसूयन्यायो नाम कः इति चेत् उच्यते राजसूयन्यायो नाम राजा राजसूयेन स्वराज्यकामो यजेते इत्यत्र पठितः राजा कर्ता अयं कर्ता राजा तावत् प्रयोग अन्वयी गुणः कर्तुः प्रयोगे एव अन्वयः
राजा ही कर्ता सः प्रयोगे अन्वयी गुणः तथा च तत्र राजा राजसूयेन स्वराज्यकामो यजेत इत्यत्र प्रयोगः विनियोग विशिष्टः विधीयते। विनियोगो नाम राजसूयेन स्वराज्यकामः इत्यत्र स्वराज्य उद्देशेन राजसूयस्य विनियोगः। विनियोगो नाम अंगत्वेन अन्वयः। स्वराज्यम् उद्दिश्य राजसूयः तत्र विधीयते। विनियोगः राजा कर्ता भवति सः प्रयोगान्वयी गुणः। प्रयोगे किल कर्ता अपेक्षितः। एवञ्च विनियोग विशिष्ट प्रयोगः राजा राजसूयेन स्वराज्यकामो यजेते तत्र विधीयते। तद्वत् प्रकृतेऽपि अत्र कृत्वा पशुकामो हि एतेन यजेत इत्यस्ति। कृत्वा इत्यत्र त्वा प्रत्ययः समानकर्तृकयोः पूर्वकाले त्वा इति सूत्रम्। त्वा प्रत्ययस्य केवलं कालो नार्थः, पूर्वकालः नार्थः, केवलं नार्थः, किन्तु कर्तापि अर्थः। तथा च किं भवति रेवती ऋगधिकरणक वारवन्तीय सामक अग्निष्टोमस्तोत्र भावना विशिष्टः यः कालः त्वाप्रत्ययार्थ कालः त्वाप्रत्ययार्थः कर्ता तद्विशिष्ट भावनान्तरं विधीयते। तद्विशिष्ट याग भावना विधीयते। भावनान्तरम् इति तु मास्तु इदानीं। तद्विशिष्टा याग भावना अग्निष्टुद्याग भावना विधीयते इति स्थितिः। प्रयोगोऽपि अन्तर्भवति इति कृत्वा राजसूय न्यायः इत्युक्तम्। तत्र यथा राजा प्रयोगान्वयी गुणः अत्रापि प्रयोगान्वयी गुणः कर्ता कालश्च वर्तते इति। सिद्धान्तिनापि वायव्यवाक्ये एवमेव अन्वयः उच्यते। सिद्धान्तिना कुत्र तथा उच्यते चेत् वायव्यासु एकविंशम् अग्निष्टोमसाम कृत्वा ब्रह्मवर्चसकामो हि एतेन यजेत इत्यत्र अर्थवर्णनं किं क्रियते। अयम् अग्निष्टुद्यागः ब्रह्मवर्चसफलाय वायव्यर्गाधिकरणक एकविंशस्तोमक अग्निष्टोमस्तोत्र भावनोत्तरकाल विशिष्ट तया विधीयते। अयमेव अग्निष्टुद्यागः विधीयते इति किल सिद्धान्ते उच्यते। तत्र तु यागभेदः नास्ति, अत्रापि यागभेदः नास्ति। एतस्यैव रेवतीषु इति वाक्येऽपि इति पूर्वपक्षी मन्यते। नाम एतेन यजेत इत्यत्र यागान्तरं नास्ति। पूर्वं कृत्वा इति पर्यन्तं या विशिष्टा भावना वर्तते सा भावना केवलं विनियोग परा नास्ति, किन्तु तत्र प्रयोगान्वयोऽपि भवति इति आशयः एतेषाम्। एतस्मिन् मते यागभेदः नास्ति इति। द्वितीयस्तु पूर्वपक्षः नात्र राजसूयन्यायः। अत्र राजसूयन्यायः भवितुं नार्हति।
कुतः प्रयोगः अग्निष्टोमस्तोत्रोत्तरकालत्वम् वस्तुतः कालोऽपि प्रयोगान्वयी गुण एव अत्र प्रयोगशब्देन कालभिन्नः प्रयोगः उच्यते किमनन्तरं किं कर्तव्यम् इति सर्वेषाम् एकः क्रमः वर्तते किल सः क्रमः प्रयोगविधिज्ञाप्यः वर्तते प्रयोगविधिज्ञाप्यः क्रमः एव प्रयोगशब्देन उच्यते सः प्रयोगः अग्निष्टोमस्तोत्रोत्तरकालत्वञ्च वायव्यवाक्येनैव प्राप्तम् इति कृत्वा अग्निष्टोम स्तोत्रानुवादेन रेवती विधिः कर्तव्यः फलोद्देशेन अग्निष्टुतः विनियोगः विधातव्यः इति वाक्यभेदः एकस्मिन् वाक्ये विधानद्वयं भवति चेत् वाक्यभेदः भवति वायव्यवाक्ये एवं वाक्यभेदः न भवति वा इति चेत् तत्र वदति तत्र न भवति कुतः इति चेत् तस्य वायव्यासु एकविंशम् अग्निष्टोम साम कृत्वा ब्रह्मवर्चसकामो हि एतेन यजेत इति वाक्यम् तत्र अतिदेशेन अग्निष्टोमस्तोत्रोत्तरकालत्वादिकम् प्राप्तम् तथापि ततः पूर्वमेव प्रयोगविशेषणतया एतत् सर्वं विधीयते अतिदेशेन अग्निष्टोमस्तोत्रोत्तरकालत्वं यागे ज्ञायते प्रकृतौ सोमयागे अग्निष्टोमस्तोत्रोत्तरकालत्वं यागे लब्धम् तथैव अग्निष्टुति कर्तव्यं भवति प्रकृतिवद् विकृतिः कर्तव्या इति चोदकवाक्येन यावत् उत्तरकालादिः प्राप्यते ततः प्रागेव प्रयोगविशेषणतया उत्तरकालत्वं विहितम् कुत्र वायव्यासु इति वाक्ये अतः पूर्वप्रवृत्ति अंगीकारेण वाक्यभेदः परिहृतः पूर्वप्रवृत्तौ सत्यां विशिष्टस्य एकस्य विधानात् अनेक विधानेपि न दोषः अप्राप्ते तु विधीयन्ते बहवोऽपि एकयत्रतः इति अत्र तु तथा कर्तुं न शक्यते कुतः वायव्यवाक्यस्यापि क्लृप्तत्वेन अस्य पूर्वप्रवृत्ति अंगीकार अनुपत्तेः इति वायव्यवाक्यं क्लृप्तमस्ति अतिदेशस्तु न क्लृप्तः अतिदेशात् पूर्वं वायव्यवाक्यं प्रापयति उत्तरकालत्वादिकम् इति वक्तुं शक्यते परन्तु प्रकृते तथा वक्तुं न शक्यते कुतः अतिदेशवाक्यापेक्षया वायव्यवाक्यं क्लृप्तमिति वक्तुं शक्यते रेवती वाक्यापेक्षया वायव्यवाक्यम् अक्लृप्तमिति वक्तुं न शक्यते तदपि वाक्यमेव पूर्वप्रवृत्तिः वक्तुं न शक्यते तदपेक्षया वायव्यवाक्यापेक्षया इदं वाक्यं रेवती वाक्यं पूर्वमेव प्रयोगमपि विशेषणतया विदधाति इति वक्तुं न शक्यते आचार्य अत्र पूर्वप्रवृत्ति इत्यनेन अतिदेशो अभिप्रयते वा उत अतिदेशः अभिप्रयते वा पूर्वप्रवृत्ति नाम अतिदेशापेक्षया पूर्वप्रवृत्ति अतिदेशो नाम उपमानप्रमाणेन प्राप्तिः आग्नेयवत् सौर्यं चरुन् निर्वपेत् ब्रह्मवर्चसकामः आग्नेयवत् इति एकं पदं तत्र अध्याह्रियते अग्नेयवत् उपमानप्रमाणेन तर्हि अत्र अतिदेशस्य अवकाशो नास्ति इत्यायाति एतत् सर्वं यदा क्रियते ततः पूर्वमेव
तस्य वायव्यास एकविंशम् अग्निष्टोम साम कृत्वा ब्रह्मवत्स कामो ह्येतेन यजेते इति वेदवाक्यं पूर्वमेव प्रवृत्तं सत् उत्तरकालत्वादि विशिष्ट प्रयोगं सर्वं विदधाति। तर्हि विशिष्ट विधाने वाक्यभेदः न भवति। प्रकृते रेवती वाक्यस्य वायव्यवाक्यस्य च एत विचारः न भवति। वायव्यवाक्यं पूर्वमेव तद् प्रवर्तयति। पूर्वमेव अग्निष्टोमस्तोत्रोत्तरकालत्वं प्रयोगञ्च प्रापयति। एवञ्च प्रयोगप्रापणार्थं रेवती वाक्यम् असमर्थम्। तत्र प्रश्नः विनिगमना विरहः इति। किं तद्वाक्येन रेवती वाक्येन अग्निष्टोमस्तोत्रोत्तरकालत्वं प्रयोगश्च विधीयते वा, वायव्यवाक्येन तदुभयं विधीयते वा इत्यत्र विनिगमना विरहः इति पृष्टम्। प्राथम्यस्यैव नियामकत्वात् वायव्यवाक्यं प्रथममस्ति, अनन्तरमेव रेवती वाक्यमस्ति। तर्हि वायव्यवाक्येन अग्निष्टोमस्तोत्रोत्तरकालत्वं प्रयोगश्च यदि प्राप्तः तर्हि तदनन्तरं रेवती वाक्येन तद् प्रापयितुं न शक्यते। तर्हि परिशेषात् रेवती वाक्यं किं विदधाति? रेवतीं विदधाति। रेवत्यधिकरणक वारवन्तीयं विदधाति। रेवत्यधिकरणक वारवन्तीयं विदधाति। रेवत्याः ऋचः तासु ऋक्षु वर्तमानं साम विदधाति। रेवत्यधिकरणकं वारवन्तीयं साम विदधाति। अथवा रेवती ऋचः एव विदधाति। कुतः अयं मतभेदः इति चेत् वारवन्तीयम् अग्निष्टोम सामकार्यम् इति अन्यद् वाक्यमेकमस्ति। वारवन्तीयम् अग्निष्टोम सामकार्यम् इति अन्यद् वाक्यमस्ति। तेन वाक्येन वारवन्तीयमपि लब्धम्, साम लब्धम्। तर्हि वारवन्तीयं सामापि लब्धम्, वारवन्तीयं सामापि लब्धम्। तर्हि अलब्धं किम्? रेवती मात्रम्। तदेव उच्यते रेवत्याख्यः गुणः अप्राप्तत्वात् फलोद्देशेन विधीयते। नाम वारवन्तीय आश्रितेन, वारवन्तीयस्य आश्रयः किल, वारवन्तीयेन रेवतीभिः ऋग्भिः वारवन्तीय अधिकरणभूताभिः फलं भावयेत् इति वक्तव्यम्। वारवन्तीयम् अग्निष्टोम साम कार्यम् इति प्राकरणिकेन वाक्येन वारवन्तीयस्यापि प्राप्तत्वात्। रेवत्यधिकरणे एतस्यैव रेवतीषु वारवन्तीयम् अग्निष्टोम साम कृत्वा पशुकामो ह्येतेन यजेत इति वाक्ये राजसूयन्यायेन अग्निष्टुद्यागस्यैव विनियोग विशिष्ट प्रयोग विधिः इति आद्यः पूर्वपक्षः। द्वितीयस्तु तत्र राजसूयन्यायस्य असम्भवात् फलोद्देशेन गुणमात्रं विधीयते इति। तत्रापि पक्षद्वयमुक्तं। रेवत्यधिकरणक वारवन्तीयाख्यं साम विधीयते अथवा रेवत्याख्यः गुणः विधीयते। वारवन्तीयं तु प्राकरणिकेन वारवन्तीयम् अग्निष्टोम साम कार्यम् इति वाक्येन लब्धम् इति च पक्षद्वयमुक्तम्। तत्र प्रश्नः न च अन्त्यपक्षे तृतीयान्तेन एतच्छब्देन विलिङ्गसङ्ख्यत्वात्
रेवतीमात्रनिर्देश अनुपपत्तिः इति। तत्र पृच्छति पक्षद्वयमुक्तम्। रेवत्यधिकरणकवारवन्तीयाख्यं सामविधीयते फलोद्देशेन इति एकः पक्षः। वारवन्तीयस्य प्राकरणिकेन वाक्यान्तरेण प्राप्तत्वात् रेवत्याख्यः गुणः फलोद्देशेन विधीयते इति द्वितीयः पक्षः। तत्र अन्त्यपक्षः नाम द्वितीयपक्षः। रेवत्याख्यः गुणः विधीयते इति पक्षः। तस्मिन् पक्षे पशुकामो हि एतेन यजेत इत्यत्र एतच्छब्दस्य नपुंसकलिङ्गत्वात् एकवचनान्तत्वाच्च तेन शब्देन रेवतीनां परामर्शः न सम्भवति विलिङ्गसङ्ख्यत्वादिति। अत्र रेवतीनां विधेयत्वे स्त्रीलिङ्गत्वं बहुवचनान्तत्वं च वर्तते गुणवाचकपदस्य। एतेन इति शब्दस्य तु नपुंसकत्वम् एकवचनान्तत्वं च अस्ति। अतः विरुद्धलिङ्गसङ्ख्यावत्वात् एतच्छब्देन रेवतीनां परामर्शः न सम्भवति इति प्रश्नः। परामर्शाभावे च कथं तासां फलोद्देशेन विधानम् इति तात्पर्यम्। तत्र उत्तरं तेन रेवतीविशिष्टवारवन्तीयनिर्देशेऽपि दाक्षायणयज्ञन्यायेन अप्राप्तरेवतीमात्रस्यैव फलसम्बन्ध उपपत्तेः। अत्र सिद्धान्ती वदति एतच्छब्देन रेवतीनां परामर्शः इति अस्माभिः नोच्यते। रेवत्यधिकरणकवारवन्तीयस्यैव एतच्छब्देन परामर्शः, तस्यैव च फलोद्देशेन विधानं, तथापि अप्राप्तत्वात् विधेस्तात्पर्यं रेवतीनां विधाने एव न तु वारवन्तीयस्य विधाने इति। कुत्र एवं दृष्टमिति चेत् द्वितीयाध्यायस्य तृतीयपादे दाक्षायणयज्ञाधिकरणम् इत्येकमधिकरणम्। तत्र दाक्षायणयज्ञेन सुवर्गकामो यजेत इति वाक्यं विचारितम्। तत्रापि आवृत्तिरूपः गुणः फलोद्देशेन विधीयते इत्येव सिद्धान्तः, परन्तु आवृत्तिमात्रबोधकं पदं किमपि नास्ति। दाक्षायणशब्दस्य एवं व्युत्पत्तिः स्वीक्रियते। दक्षस्य यजमानस्य इमे दाक्षाः नाम ऋत्विजः, तत्कर्तृकम् अयनम् अर्थात् आवृत्तिः यस्मिन् यागे वर्तते सः दाक्षायणः। अतः आवृत्तिविशिष्टयागस्यैव वाचकं पदमस्ति, तस्यैव विधानं सम्भवति फलोद्देशेन। तथापि यागस्य पूर्वमेव प्राप्तत्वात् प्राप्ताप्राप्तविवेकन्यायेन आवृत्तिरूपस्य गुणस्यैव फलोद्देशेन विधानं फलति। तद्वदत्रापि रेवतीविशिष्टवारवन्तीयस्य विधानेऽपि वारवन्तीयस्य अन्यतः प्राप्तत्वात् रेवतीमात्रस्य फलोद्देशेन विधाने तात्पर्यम् इति सिद्धान्तिनः समाधानम्। तदेव वदति तेन नाम एतच्छब्देन रेवतीविशिष्टवारवन्तीयनिर्देशेऽपि, तत्र तु विलिङ्गसङ्ख्यत्वं नास्ति, वारवन्तीयपदस्यापि नपुंसकत्वम् एकवचनान्तत्वं च अस्ति, एतच्छब्दस्यापि एकवचनान्तत्वं नपुंसकत्वं च अस्ति इति कृत्वा विलिङ्गसङ्ख्यत्वाभावात् रेवतीविशिष्टवारवन्तीयनिर्देशः सम्भवति एतच्छब्देन। तथापि यथा दाक्षायणयज्ञ अधिकरणे प्राप्ताप्राप्तविवेकेन आवृत्तेरेव विधेयत्वं स्वीक्रियते, तद्वदत्रापि रेवतीनामेव विधेयत्वं तासामेव च फलसम्बन्धः। अतः दधिन्यायेन गुणफलसम्बन्ध एव युक्तः। दधिन्यायो नाम दध्ना इन्द्रियकामस्य जुहुयात् इति इन्द्रियकामाधिकरणन्यायः। तेन न्यायेन अत्र रेवत्याख्यः गुणः फलोद्देशेन विधीयते इति समाधानम्। एवं प्राप्ते सिद्धान्तः उच्यते अत्र गुणफलसम्बन्धः इति वक्तुं न शक्यते, यतः गुणफलसम्बन्धस्थले आश्रयः कश्चित् वक्तव्यः, अत्र तु आश्रयस्य लाभः न सम्भवति इति। तत्र ग्रन्थः सिद्धान्तस्तु नात्र आश्रयलाभः शक्यते वक्तुम्। अत्र अस्मिन् वाक्ये एतस्यैव रेवतीषु वारवन्तीयम् अग्निष्टोमसाम कृत्वा पशुकामो ह्येतेन यजेत इति वाक्ये यदि फलोद्देशेन रेवत्याख्यः गुणः विधीयते इत्युच्यते, तर्हि रेवतीनां तावत् सिद्धरूपत्वेन आश्रयसापेक्षता अस्ति। सिद्धरूपस्य द्रव्यस्य साक्षात् साधनत्वस्वीकारे क्रिया अनाविष्टस्यापि तस्य साधनत्वापत्तिः। नाम दध्ना इन्द्रियकामस्य जुहुयादित्यत्र केवलस्य दध्नः साधनत्वम् उच्यते चेत् शिक्यस्थेनापि दधिना इन्द्रियप्राप्तिर्भवेत्, तथा तु न स्वीक्रियते।
होमः यदा आश्रयः भवति तदा दध्नः इन्द्रियसाधनत्वं स्वीक्रियते। तद्वत् अत्रापि सिद्धस्य रेवत्याख्यस्य गुणस्य आश्रयापेक्षा अस्ति, परन्तु आश्रयः कोऽपि न लभ्यते इति पूर्वपक्षस्य दूषणम्। तदुपपादयति यागस्य तावत् प्रकृतत्वेऽपि अग्निष्टोमसाम इत्यनुवाद अनुपपत्तेः न साक्षात् आश्रयत्वम्। अत्र केषाम् आश्रयत्वं सम्भवति इति विकल्प्य दूषयति। प्रथमतः प्रकृतस्यैव अग्निष्टुद्यागस्य आश्रयत्वं सम्भवति वा इति चेत् गुणस्य तावत् दृष्टविधया आश्रय उपकारकत्वं वक्तव्यम्, अदृष्ट अद्वारकसम्बन्धेन उपकारकत्वं वक्तव्यम्, परन्तु अत्र तथा नास्ति। यागं प्रति अग्निष्टोमस्तोत्रमङ्गम्, स्तोत्रं प्रति च रेवतीनाम् अङ्गत्वं वक्तव्यम्, परन्तु तत्र स्तोत्रस्य यागोपकारकत्वम् अदृष्टद्वारैव इति कृत्वा आश्रयत्वं न सम्भवति। किञ्च आश्रयत्वं सम्भवति चेदपि यागस्य एतस्यैव रेवतेषु वारवन्तीयम् अग्निष्टोमसाम कृत्वा इत्यस्ति। तत्र अग्निष्टोमसामपदेन आश्रयः समर्प्यते इति वक्तव्यम्, परन्तु तस्य पदस्य यागपरामर्शकत्वं न सम्भवति। तस्मात् यागस्य प्रकृतत्वम् अस्ति चेदपि अग्निष्टोमसाम इति पदेन अनुवादः नोपपद्यते इति कृत्वा न तस्य आश्रयत्वं सम्भवति। अस्तु, तर्हि यागस्य साक्षात् आश्रयत्वाभावेऽपि स्तोत्रद्वारा आश्रयत्वं भवतु, अथवा यागं त्यक्त्वा स्तोत्रस्यैव नाम अग्निष्टोमस्तोत्रस्यैव साक्षात् आश्रयत्वं भवतु रेवत्याख्यं गुणं प्रति इति चेत् तद्दूषयति। अग्निष्टोमस्तोत्रद्वारा तस्यैव वा साक्षात् आश्रयत्वं तु अग्निष्टोमस्तोत्रस्य अतिदेशतः स्तोत्रान्तरसाधारण्येन उपस्थितत्वात् अनाशङ्क्यम्। यदि अग्निष्टुद्यागः आश्रयः किन्तु अग्निष्टोमस्तोत्रद्वारा एव इत्युच्यते, अथवा यागं त्यक्त्वा अग्निष्टोमस्तोत्रमेव साक्षात् आश्रयः इत्युच्यते, तत्र पक्षद्वयेपि अयं दोषः भवति। अग्निष्टोमस्तोत्रमेव द्वारम् इत्यत्र नियामकं नास्ति। अग्निष्टोमस्तोत्रं यथा उपस्थितम् अतिदेशतः तथा स्तोत्रान्तराणि अपि उपस्थितानि वर्तन्ते। तर्हि कुतः अग्निष्टोमस्तोत्रस्यैव द्वारत्वं न अन्येषाम् इत्यत्र नियामकं नास्ति। एवं साक्षात् अग्निष्टोमस्तोत्रस्य आश्रयत्वम् उच्यते चेदपि अन्येषामपि स्तोत्राणां भवतु इति प्रश्नः तिष्ठति। तस्मात् नियामकाभावात् अग्निष्टोमस्तोत्रस्य च अतिदेशतः स्तोत्रान्तरसाधारण्येनैव उपस्थितत्वात् अग्निष्टोमस्तोत्रस्यैव आश्रयत्वम् इति वक्तुं न शक्यते। तत्र पूर्वपक्षी वदति आतिदेशिकी उपस्थितिर्मास्तु, औपदेशिकी उपस्थितिरेव वर्तते। यतः अस्माद्वाक्यात् पूर्वं पठितं वाक्यं तस्य वायव्यासु 21 अग्निष्टोमसाम कृत्वा ब्रह्मवर्चसकामो हि एतेन यजेत इति वाक्यम्। तत्र अग्निष्टोमसाम इति अग्निष्टोमस्तोत्रं पदेनैव उपस्थापितं वर्तते। अतः अस्माद्वाक्यात् पूर्वम् औपदेशिकी उपस्थितिरेव वर्तते अग्निष्टोमस्तोत्रस्य इति कृत्वा तस्य आश्रयत्वं भवतु। औपदेशिकी उपस्थितिस्तु स्तोत्रान्तरसाधारणी नास्ति, केवलम् अग्निष्टोमस्तोत्रस्यैव वर्तते, अतः नियामकम् अस्ति इति चेत् तत्र सिद्धान्ती वदति आतिदेशिक ऋग्बाधसम्भवे औपदेशिक तद्बाधस्य अन्याय्यत्वेन विशिष्य उपस्थितेराश्रयत्व असाधकत्वात्। सत्यं पूर्ववाक्येन औपदेशिकी उपस्थितिः अग्निष्टोमस्तोत्रस्य भवति, परन्तु ताम् उपस्थितिम् उपजीव्य यदि आश्रयत्वम् उच्यते तर्हि तत्र वायव्यानामपि प्राप्तिर्भविष्यति। यतः पूर्ववाक्ये वायव्यासु 21 अग्निष्टोमसाम कृत्वा इत्यस्ति, तर्हि अग्निष्टोमस्तोत्रसाधनत्वेन वायव्यऋचामपि प्राप्तिः भवति उपदेशात्। तर्हि अत्र रेवतीभिः वायव्यानां बाधः इति वक्तव्यम्। तर्हि उपदेशात् प्राप्तस्य बाधः वक्तव्यः। तदपेक्षया अतिदेशादेव अग्निष्टोमस्तोत्रस्य प्राप्तिः, तदानीं तु अतिदेशात् ऋगन्तरमपि प्राप्नोति, तस्य आतिदेशिकस्य ऋगन्तरस्य रेवतीभिः बाधः इति चेत् तत्र लाघवमस्ति। उपदेशात् प्राप्तस्य बाधापेक्षया अतिदेशात् प्राप्तस्य बाधाङ्गीकरणमेव न्याय्यम्। तस्मात् अत्र विशिष्य उपस्थितिस्तावत् अप्रयोजिका भवति। विशिष्य उपस्थितिः अग्निष्टोमस्तोत्रस्य अस्ति चेदपि तदुपजीवने गौरवं भवति।
आतिदेशिक्याः उपस्थितेः उपजीवने लाघवं भवति इति कृत्वा विशिष्य उपस्थितेः आश्रयत्वसाधकत्वं नास्ति इति उत्तरम्। तत्र पुनः पूर्वपक्षी वदति गीतिषु सामाख्या इति सूत्रं वर्तते। तर्हि साम्नां तावत् गायति धातुवाच्यत्वम् अस्ति। धातुवाच्यत्वे तेषां क्रियारूपत्वं स्वीकर्तव्यम्। क्रियाणां तावत् आश्रयापेक्षा नास्ति। सिद्धद्रव्याणामेव साक्षात् साधनत्वं नास्ति इति कृत्वा आश्रयापेक्षा वर्तते अतिव्याप्तिवारणाय। अत्र साम्नां तावत् क्रियारूपत्वेन आश्रयापेक्षैव नास्ति। अतः अत्र रेवत्यधिकरणकवारवन्तीयस्यैव विधेयत्वात् वारवन्तीयस्य साम्नश्च क्रियात्मकत्वेन आश्रयापेक्षा अभावात् अत्र आश्रय अलाभेऽपि न क्षतिः इति पूर्वपक्षी पृच्छति। न च साम्नः गायति धातुवाच्यत्वेन क्रियारूपत्वात् आश्रय अलाभेऽपि न क्षतिः इति प्रश्नः। तत्र समाधानम् उच्यते साम्नः ध्वन्यात्मक स्वरसमाहाररूपत्वेन वाक्यशेषादौ प्रसिद्धस्य सिद्धरूपतया धातुवाच्यत्वस्य अप्रयोजकत्वात्। अस्तु, साम्नां धातुवाच्यत्वम् अस्ति चेदपि साम नाम ध्वन्यात्मकस्वराणां समाहारः, ध्वनीनां समाहारः इति प्रसिद्धिर्वर्तते। तर्हि शब्दरूपमेव साम, शब्दानां तु द्रव्यत्वं मीमांसकमते स्वीक्रियते। अतः साम्नां सिद्धरूपत्वमेव अस्ति। सिद्धरूपस्य तस्य आश्रयापेक्षा तु अवश्यं भवति। तर्हि धातुवाच्यत्वम् अस्ति खलु इति चेत् धातुवाच्यत्वं सत्ता ज्ञानादीनामपि अस्ति, परन्तु तेषां वस्तुतः क्रियारूपत्वं नास्ति। तद्वत् अत्रापि धातुवाच्यत्वम् अप्रयोजकम्, तेन क्रियारूपत्वं न सिद्ध्यति इत्युक्तम्। अनन्तरं बाधिकायुक्तिरपि उच्यते। यदि साम्नः आश्रयापेक्षा नास्ति इत्युच्यते तर्हि उत्तराधिकरणे नाम सौभराधिकरणे यो वृष्टिकामः योन्नाद्यकामः यः स्वर्गकामः स सौभरेण स्तुवीत इत्यस्मिन् वाक्ये वृष्ट्यादिफलोद्देशेन सौभरं विधीयते। तत्र आश्रयः ब्रह्मसामाख्यं स्तोत्रम् इति उच्यते। तर्हि तत्रापि सौभरस्य सामरूपत्वात् तस्य आश्रयापेक्षा नास्ति इति स्तोत्रस्य आश्रयत्वं मास्तु। तदेव वदति अन्यथा नाम स्तोत्रस्य क्रियारूपत्वेन आश्रय अपेक्षा शून्यत्वे सौभरस्यापि स्तोत्राश्रयत्व अनुपपत्तेः। अव्यविहित उत्तराधिकरणे इदं वक्ष्यते। सौभरः ब्रह्मसामाख्य स्तोत्र आश्रितः वृष्ट्यादि साधनत्वेन विधीयते इति। तर्हि तेन विरोधः भवति। एवं साम्नां क्रियारूपत्वेन आश्रयापेक्षा नास्ति इत्युच्यते चेत् अस्मिन्नेव वाक्ये अग्निष्टोमसाम कृत्वा इति अनुवादः व्यर्थः। तेन आश्रयसमर्पणे एव तस्य सार्थक्यं भवति। अन्यथा अग्निष्टोमसाम इत्यादि अनुवादस्य अनुपपत्तिः नाम वैयर्थ्यमेव भवति। तस्मात् साम्नः सिद्धरूपत्वमेव, अतः आश्रयापेक्षा अस्ति इति वक्तव्यम्। तदेव उक्तं वारवन्तीयसाम्ना आश्रय अनपेक्षणे अग्निष्टोमसाम इत्याद्यनुवाद अनुपपत्तेश्च। अतः साम्नः आश्रयसापेक्षत्वात् न तावत् प्रकरणेन आश्रयलाभः इति सिद्धान्तेन उच्यते। रेवत्यधिकरण सिद्धान्ते न च वारवन्तीयम् अग्निष्टोमसामकार्यम् इति ग्रन्थः इदानीं विव्रियते। सिद्धान्ते उच्यते रेवत्याधारक वारवन्तीयेन अग्निष्टोमस्तोत्राश्रितेन पशुरूपफलं भावयेत् इति वाक्यार्थः वक्तव्यः इति पूर्वपक्षी। सिद्धान्ती वदति अयम् आश्रयः कथं लब्धः इति पृच्छति। अत्र पूर्वपक्षी वदति वारवन्तीयम् अग्निष्टोमसामकार्यम् इति अस्मिन् प्रकरणे एकं वाक्यं वर्तते। तद् वाक्यात् आश्रयः लभ्यते इति। वारवन्तीयम् अग्निष्टोमसामकार्यम् इत्यत्र अग्निष्टोमशब्दस्य अग्निष्टोमस्तोत्रमर्थः। अग्निष्टोमस्तोत्रम् अत्र विधीयते वा
न वा इति प्रश्नः। अंगत्वेन विधीयते चेत् अंगत्वं परोद्देशप्रवृत्तकृतिव्याप्यत्वरूपम् अथवा परोद्देशप्रवृत्तकृतिकारकत्वेन विहितत्वम् अंगत्वम् इति लक्षणं वर्तते इति कृत्वा अंगत्वं गुरुभूतम् तदपेक्षया आश्रयत्वम् अग्निष्टोमस्तोत्रस्य अनेन वाक्येन लभ्यते इति चेत् तर्हि लाघवं भवति। आश्रयत्वं तु कर्मत्व अपरपर्यायम् इति गौरवभिया इति ग्रन्थस्य अर्थः। अत्र प्राकरणिकेन वाक्येनैव इत्यस्ति। अग्निष्टुत्यागात् पूर्वम् चतुष्टोम अग्निष्टुत् प्रकरणम् एकमस्ति। तत्र इदं वाक्यम् आम्नातम्। अग्निष्टुत् प्रकरणे इदं वाक्यम् नाम्नातम्। तर्हि प्राकरणिकेन इति कथम् उक्तम् इति प्रश्नः। तत्र उच्यते चतुष्टोमः निकायी भवति। निकायी शब्देन षट् निकायिनः तत्र उक्ताः। तत्र एकस्य धर्माः अन्यत्र अतिदिश्यन्ते। चतुष्टोमः निकायी भवति, अग्निष्टुत् अपि निकायी भवति। निकायित्वात् चतुष्टोम अग्निष्टुत् धर्माः अस्मिन् अग्निष्टुत् यागे अनुवर्तन्ते अतिदिश्यन्ते इति कृत्वा प्राकरणिकवाक्येन इति कथितम्। अत्र पूर्वपक्षिणः अभिप्रायः अनेन वाक्येन अग्निष्टोमस्तोत्रस्य आश्रयत्वं लभ्यते। तर्हि आश्रय अलाभः इति कथं वक्तुं शक्यते इति तत्र समाधानं वदति। तत्र किं विधीयते अत्र रेवती आधारक वारवन्तीयं विधीयते वा रेवती मात्रं विधीयते वा। रेवत्यः ऋचः तदृग आधारक वारवन्तीयं विधीयते इति पक्षे अग्निष्टोमस्तोत्रम् आश्रयः भवितुमर्हति। रेवती मात्रं विधीयते इति पक्षे ऋचाम् अग्निष्टोमस्तोत्रं कथम् आश्रयः भवितुमर्हति। स्तोत्राणाम् रेवत्य आधारकत्वं न भवति। अयम् आशयः ऋक् आधारः तत्र सामगानं भवति। सामगानं यदा क्रियते तर्हि स्तोत्रं भविष्यति। स्तोत्रं गुणिनिष्ठ गुणाभिधानम्। साम्ना यत्र गुणिनिष्ठ गुणाभिधानं भवति स्तोत्रम् इत्युच्यते। एवञ्च साम्नः आश्रयः भवति। साम्नः आश्रयो भवति अग्निष्टोमस्तोत्रम्। ऋचाम् अग्निष्टोमस्तोत्रम् आश्रयः न भवति इति। अस्तु सामैव विधीयते इति चेत् साम्नः गुणत्वं तु विधेः अप्राप्तरेवती मात्र संक्रमणादेव असंभवी इति ग्रन्थः। तत्र साम्नः विधानं तु न सम्भवति। कुत इति चेत् साम तु लब्धमेव।
सामलब्धम् विधिस्तावत् रेवत्याधारक वारवन्तीये व्यापृतः वर्तते। तत्र वारवन्तीय साम्नः लब्धत्वात् विधिः अप्राप्ते हि शास्त्रम् अर्थवत् इति न्यायेन ऋक्षु एव संक्रामति। तत्पूर्वे उक्तमस्ति तदेव अत्र उपवादयति। फलपदम् नास्ति चेत् विधिः यद्विषये अप्राप्ततया व्याप्रियते तस्यैव प्रयोजनाकांक्षया फलसम्बन्धः उपोदोहनेन पशुकामस्य प्रणये इत्यस्ति। तत्र पशुकामस्य इति पदम् नास्ति इति मन्यताम्। गोदोहनेन प्रणये इति भवति। तत्र प्रणयनम् न विधातव्यम्। अपः प्रणयति इति वाक्येन प्रणयनम् पूर्वमेव प्राप्तम्। तर्हि अयम् विधिः कुत्र अप्राप्ततया व्यापृतः वर्तते? गोदोहने। तर्हि पशुपदम् तत्र योज्यते चेत् पशुना सम्बन्धः गोदोहनस्यैव भवति। अस्य आश्रयः केनापि प्रकारेण लब्धुम् न शक्यः इति वदति। तत्र वदति एतावता किमायाति पशुपदाभावे वारवन्तीयम् साम प्राकरणिकवाक्येनैव प्राप्तम्। वारवन्तीयम् अग्निष्टोम सामकार्यमिति वाक्येनैव प्राप्तम्। अयम् विधिः अप्राप्त रेवती मात्र विषयकः सम्पद्यते इति ऋचामेव फलसम्बन्धो वक्तव्यः। परन्तु आश्रयः केनापि प्रकारेण न लभ्यते। अनेनैव वाक्येन आश्रयविशिष्टगुणविधानं स्वीक्रियते अथवा आश्रयगुणविशिष्टभावनाविधानं स्वीक्रियते। तत्र कारणं वदति क्लुप्तप्रयोजनत्वात् इति। अग्निष्टोमस्तोत्रस्य प्रकृतितः अतिदेशेन यागांगत्वम् इति प्रयोजनं क्लुप्तम् इति क्लुप्तप्रयोजनत्वात् अग्निष्टोमस्तोत्रस्य प्रकृते आश्रयतासम्बन्धेन वैशिष्ट्यं स्वीक्रियते, न तु कारकतासम्बन्धेन वैशिष्ट्यं स्वीक्रियते। अतः आश्रयविशिष्ट गुणः विधीयते इति कथनेन गुणांगत्वम् आश्रयस्य भविष्यति इति न भ्रमितव्यम्। यत्र कारकतासम्बन्धेन अन्वयः भवति तत्रैव अंगत्वम्। दध्ना जुहोति दधि अंगम्। कारकतासम्बन्धेन दध्नः अन्वयः तत्र वर्तते। तृतीया विभक्तिः कारणत्वार्थिका। कारकतासम्बन्धेन यत्र अन्वयः वर्तते तत्रैव अंगत्वम्। प्रकृते तावत् अग्निष्टोमस्तोत्रस्य क्लुप्तप्रयोजनत्वं वर्तते। अतिदेशेन यागांगत्वं लभ्यते। यागांगत्वम् अग्निष्टोमस्तोत्रस्य वक्तव्यम्। तत् कथम् उच्यते? अधिदेशेनैव तदुच्यते। अतः अग्निष्टोमस्तोत्रस्य रेवत्यङ्गत्वं न वक्तव्यम्। आश्रयविशिष्टगुण इति कथनेऽपि तद्वैशिष्ट्यं कारकत्वरूपं नास्ति। तद्वैशिष्ट्यं केवलं
केवलम् आश्रयत्वरूपमेव। रेवतीषु अग्निष्टोमस्तोत्र विशिष्टत्वम् उच्यते। इदं विशिष्टत्वं कारकत्वरूपं चेत् तर्हि किं भवति? रेवतीः प्रति अग्निष्टोमस्तोत्रम् अङ्गं स्यात् इति प्रश्नः। तत्र समाधानम् उच्यते अग्निष्टोमस्तोत्रस्य किं कार्यमिति अधिदेशेनैव ज्ञातम्। अतः अत्र अग्निष्टोमस्तोत्रस्य रेवती सम्बन्धः आश्रय आश्रयीभाव एव, न तु कारकभावः। लाघवेन आश्रयता सम्बन्धेनैव वैशिष्ट्य अङ्गीकारादिति ग्रन्थः एवकारेण कारकत्वसम्बन्धेन वैशिष्ट्यं नाङ्गीक्रियते इति न गुणाङ्गतापत्तिः आश्रय वैशिष्ट्यं रेवतीषु उच्यते इति कृत्वा रेवतीनाम् अंगित्वम् आश्रयस्य अग्निष्टोमस्तोत्रस्य अंगत्वं भवतु इति शंका न कर्तव्या इति आशयः। एवम् उक्ते दोषः उच्यते आश्रयस्य गुणान्वय अव्युत्पत्तेः इति। अग्निष्टोमस्तोत्रम् आश्रयः इत्युच्यते, तस्य गुणे अन्वयः इति भवता उच्यते। तर्हि तथा व्युत्पत्तिः कुत्रापि नास्ति इति वदति। आश्रयस्य गुणान्वय अव्युत्पत्तेः आश्रयत्वं नाम कर्मत्वरूपमेव। भावना ही प्रथमतः कर्म आकांक्षति, किं भावयेदिति आकांक्षति। तर्हि फलं यदि कर्मत्वेन अन्वेति आश्रयः कर्मत्वेन नान्वेति। भावना किं भावयेत्, केन भावयेत्, कथं भावयेदिति आकांक्षात्रयवती। तत्र किं भावयेदिति आकांक्षायां फलं साध्यत्वेन अन्वेति। तदनन्तरम् आश्रयस्य साध्यत्वेन अन्वयः न भवति। पुनः वदामि, साध्याकांक्षा तावत् पशुरूपफलेनैव चरितार्था। अनन्तरम् आश्रयस्य अग्निष्टोमस्तोत्रस्य तत्र अन्वयः न भवति इति। तदेव वदति आश्रयस्य गुणान्वय अव्युत्पत्तेः। आश्रयः गुणभावनायां कथमन्वेति, करणत्वेन नान्वेति। भावार्थाधिकरण न्यायः तथा सति भवति चेत् करणत्वेन गुणं प्रति अन्वेति चेत् गुणभावनायाम् आश्रयः करणत्वेन अन्वेति चेत् तर्हि भावार्थाधिकरणे उक्तरीत्या करणत्वेन यद् अन्वेति तस्यैव फलसम्बन्धः स्यात्। किञ्च करणत्वेन आश्रयः उपस्थितश्चेत् तस्य गुणसम्बन्धः न स्यात्। इति कर्तव्यतात्वेन अन्वेति वा इति चेत् अयम् आश्रयः अग्निष्टोमस्तोत्रम् इति कर्तव्यतात्वेन नान्वेति। इति कर्तव्यतात्वेन इत्यस्य कोऽर्थः अङ्गत्वेन इत्यर्थः। अङ्गत्वेन अयम् आश्रयः अन्वेति वा इति चेत् तदपि न, यतः क्लुप्तप्रयोजनत्वम् उक्तम्। अयम् आश्रयः यागाङ्गतया क्लुप्तप्रयोजनम् अतिदेशेन इदं लब्धम्। अतः अस्य यागे अङ्गत्वं लब्धं चेत् गुणे इति कर्तव्यतया अन्वयः कथं भवति?
अतः कर्मत्वेनैव अन्वयः वक्तव्यः। तर्हि इदमपि कर्मत्वेन अन्वेति पशुरूपफलमपि कर्मत्वेन अन्वेति इत्युक्तौ भावनायाः एककर्मकत्वभङ्गापत्तिः भावनायाः द्विकर्मकत्वं स्यात्। वाजपेयाधिकरणे उक्तं भावनायाः एककर्मकत्वमेव द्विकर्मकत्वं नास्ति। बल्बजान् शिखण्डकान् कुरु इत्यत्र कृते बल्बज शिखण्डकरूप द्विकर्मकत्वम् इति पृष्ट्वा तत्र उक्तमस्ति। तत्र मीमांसकमते बल्बजैः शिखण्डकान् कुरु इत्येव अन्वयः। द्विकर्मकत्वं भावनायाः नेष्यते इति। न च कृत्वा शब्दोक्तायाम् आश्रयस्य अग्निष्टोमस्तोत्रस्य कर्मत्वात् तदुत्तरकालता विशिष्ट गुणभावनायाः आख्यात उपात्तायाः पशुकर्मकत्वात् न एकस्याः भावनायाः द्विकर्मकत्वावत्तिरिति वाच्यम् इति ग्रन्थः। तत्र उच्यते एतस्यैव रेवतीषु बारवन्तीयमग्निष्टोमसाम कृत्वा पशुकामो ह्येतेन यजेत इत्यस्ति। तत्र कृत्वा इत्यत्र एका भावना वर्तते, यजेत इत्यत्र अपरा भावना वर्तते। तत्र कृत्वा शब्द उक्तायां भावनायाम् अग्निष्टोमस्तोत्रं कर्म तदुत्तरकालता विशिष्ट गुणभावना वर्तते, एतेन यजेत इति। तस्यां भावनायाम् पशुकर्मकत्वं स्वीक्रियते। तर्हि एकस्याः भावनायाः द्विकर्मकत्वं नास्ति। कृत्वा इत्यत्र एका भावना, तस्याः भावनायाः अग्निष्टोमस्तोत्ररूप आश्रय कर्मकत्वम्। एतेन यजेत इत्यत्र अपरा भावना वर्तते, तस्याः भावनायाः पशुकर्मकत्वम्। तर्हि एकस्या एव भावनायाः द्विकर्मकत्वं नास्ति किल इति चेत् तत्र पृच्छति एतेन यजेत इत्यस्ति किल। एतेन यजेत इत्यत्र रेवती ऋग्भिः यजेत इत्यर्थः भवता वक्तव्यः। सा गुणभावना तत्र ऋग्भिः यजेत इत्युक्तौ तद् ऋक् भावना। ऋक् तावत् मन्त्रः, ऋङ् नाम मन्त्रः। मन्त्र विशिष्ट भावना इत्युक्तौ कश्चित् व्यापारः अपेक्षितः, अवच्छेदीभूत व्यापारः नाम व्यापार विशिष्ट ऋचामेव भावनायां करणत्वम्। केवल व्यापारस्य केवल ऋचा कथं करणत्वम्? तर्हि यागः अवच्छेदकः भवति। अवच्छेदकीभूत धात्वर्थ अपेक्षायां क्रियापेक्षायां यागः अवच्छेदकः भवति चेत् तर्हि किम् आयाति? रेवतीनां यागकरणत्वं भवति। एतेन यजेत इत्यत्र रेवतीभिः यागं कुर्यात् इति अर्थः भविष्यति। तर्हि रेवती ऋचां यागकरणत्वं भवति चेत् स्तोत्रकरणत्वं न स्यात्। स्तोत्रकरणत्वं न स्यात्। न स्तोत्रमेव यजेत इत्यत्र अर्थः। स्तोत्रकरणत्वेन स्वीक्रियते। एतेन यजेत इत्यस्ति। तत्र कश्चित् व्यापारः अपेक्षितः। कः व्यापारः? यागः इत्युक्तौ रेवतीनां यागकरणत्वं भविष्यति, स्तोत्रकरणत्वं न भविष्यति। स्तोत्रमेव व्यापारः इत्युक्तौ तर्हि स्तोत्रमेव व्यापारः अवच्छेदकः इत्युक्तौ तर्हि किम् आयाति?
अग्निष्टोम साम कृत्वा इत्यत्रापि स्तोत्रमेव उच्यते एतेन यजेत इत्यत्रापि स्तोत्रमेव उच्यते चेत् भावनाद्वयं न भवति भावनाद्वयं न भवति चेत् त्वाप्रत्ययः न भवति एकभावनां कृत्वा अनन्तरभावना भवति चेदेव त्वाप्रत्ययः समानकर्तृकयोः पूर्वकाले त्वा भवति यदि क्रियाद्वयम् अस्ति चेत् भावनाद्वयम् अस्ति चेत् त्वाप्रत्ययः भवति अग्निष्टोम साम कृत्वा इत्यत्र अग्निष्टोम स्तोत्रभावना उच्यते एतेन यजेत इत्यत्रापि स्तोत्रभावना उच्यते चेत् तर्हि भावनाद्वयं नास्ति चेत् किल भावनाद्वयं नास्ति किल भावनाद्वयं नास्ति चेत् त्वाप्रत्ययः अनुपन्नः एवं उच्यते रेवती विशिष्ट अग्निष्टोम स्तोत्र भावना प्रथमतः लभ्यते तदुत्तर काल विशिष्ट रेवतीकरणक यागाश्रयक भावना फलोद्देशेन विधीयते इति पश्यतु एतस्यैव रेवतीषु वारवन्तीयम् अग्निष्टोम साम कृत्वा पशुकामो हि एतेन यजेते इति वाक्यमस्ति अयं वाक्यार्थं वर्णयति पूर्वपक्षी मध्ये रेवती विशिष्ट अग्निष्टोम स्तोत्र भावना प्रथम अंशेन लभ्यते तादृश भावनोत्तर काल विशिष्टा पुनः रेवतीकरणक यागाश्रयक भावना तत्र प्रथमतः अग्निष्टोम स्तोत्रं रेवती विशिष्टं बोध्यते अनन्तरं रेवती करणक यागः आश्रयत्वेन बोध्यते द्वितीय अंशेन अनेन किं भवति भावनाद्वयमपि लभ्यते द्वितीय भावनायां रेवतीकरणक याग आश्रयत्वं वर्तते प्रथम भावनायां रेवती विशिष्ट अग्निष्टोम स्तोत्रं भवति एका तावत् रेवती विशिष्ट अग्निष्टोम स्तोत्र भावना द्वितीय भावना तावत् रेवतीकरणक याग आश्रयक भावना भावनाद्वयं सम्पादनीयम् इति भावनाद्वयं कथं सम्पाद्यते रेवती विशिष्ट अग्निष्टोम स्तोत्र भावना एका अनन्तरं एतेन यजेत इत्यस्ति किल एतत् शब्दस्य रेवती विशिष्ट वारवन्तीयम् इत्यर्थः तत्र वारवन्तीयं प्राप्तम् इति कृत्वा तदंशे विधिः नास्ति तर्हि रेवतीकरणक एतत् शब्देन किं लभ्यते रेवतीकरणक यागः लभ्यते एतेन यजेत रेवतीकरणक यागाश्रयक भावना लभ्यते इति भावनाभेदः अस्ति इत्युक्तम् परन्तु अत्र दोषः उच्यते आख्यातोपात्त भावनायाः द्विकर्मकत्वापत्तेः तदवस्थत्वात् इति एका भावना रेवतीकरणक यागाश्रयिका सैव भावना रेवती विशिष्ट अग्निष्टोम स्तोत्र भावना भवति तथा अस्ति भावनाया द्विकर्मकत्वापत्ति कथम् आख्यात उपात्ता भावना तस्यां भावनायां यागः आश्रयत्वेन अन्वेति आश्रयत्वं च कर्मत्वं तस्यां भावनायां पशुः कर्मत्वेन अन्वेति एकस्यां
आख्यातोपात्त भावनायां यागः कर्म भवति पशुश्च कर्म भवति इति कृत्वा द्विकर्मकत्वावति तत्र वदति प्रकरणाद् यागः आश्रयः इति लभ्यते पशुरेव अत्र कर्मत्वेन अन्वेति इति चेत् तत्र वदति तदानीं तृतीयान्त एतत् शब्दः वर्तते एतेन यजेत इति तस्य धातुपारार्थ्यं भवति इति कृत्वा यागपरामर्शित्वं वक्तव्यमिति कृत्वा रेवत्यादिपरामर्शकत्वे प्रमाणं न भवति इति अयमाशयः एतेन यजेत इत्यस्ति एतेन इत्यनेन रेवती परामर्श्यते रेवती विशिष्ट वारवन्तीयं परामर्श्यते तत्र रेवती मात्रं विधेयमिति कृत्वा रेवती मात्रं स्वीक्रियते वारवन्तीयस्य अन्यतः प्राप्तत्वात् रेवती कर्णक याग आश्रयक भावना पशुरूप फलोद्देशेन विधीयते तत्र आख्यात उपात्ता भावना याग आश्रयिका भवति इति कृत्वा याग कर्मिका पशु कर्मिका च भवति इति द्विकर्मकत्वं स्यात् इति सिद्धान्तिना उक्तम् तत्र पूर्वपक्षी वदति अयं यागः प्रकरणात् आश्रयत्वेन लब्धः अतः आख्यातोपात्त भावनायां यागस्य आश्रयत्वेन अन्वयः कोऽपि नास्ति आश्रयत्वेन अन्वयः उच्यते चेदेव आश्रयत्वं कर्मत्वरूपम् इति प्रश्नः भवति यागस्य आश्रयत्वं प्रकरणात् लब्धम् अत एव दध्रेर्लेकांश जुहुयात् इत्यत्र होमस्य आश्रयत्वम् अनेन वाक्येन लभ्यते इति नोक्तम् तत्र प्राकरणिकः अग्निहोत्र होमः आश्रयत्वेन लभ्यते इत्येव उच्यते अनेनैव वाक्येन अग्निहोत्र होमस्य आश्रयत्वं लभ्यते इति कुत्रापि नोच्यते प्रकरणेन उपस्थितः अग्निहोत्र होमः आश्रयः इत्येव लिखन्ति तद्वत् अत्रापि भवतु इति चेत् तत्र वदति एतेन यजेत इत्यस्ति एतेन इति शब्दस्य रेवती इत्यर्थः तर्हि यजेत इत्यस्य कोऽर्थः यागः इत्यर्थः एतत् शब्दः धातुपरार्थः भवति दध्ना जुहोति इतिवत् दध्ना जुहोति इत्यत्र धात्वर्थः न विधीयते दधि विधीयते दध्ना जुहोति इत्यत्र दधि विधीयते होमो न विधीयते तद्वत् एतेन यजेत इत्यत्र एतत् शब्दः यदि रेवती परः तर्हि यागस्य विधानमत्र नास्ति यागस्तु पूर्वेण प्राप्तः तर्हि दधिवत् अत्र रेवती विधीयते इति वक्तव्यम् तर्हि धातुपारार्थ्यं भवति धातुपारार्थ्यं नाम धात्वर्थस्य विधानं नास्ति धात्वर्थः अन्यस्य अर्थस्य विधानार्थमस्ति इति भवति अतः तृतीय विधि प्रकारः भविष्यति तदपेक्षया यागपरामर्शित्वं वक्तव्यम् रेवत्यादि परामर्शकत्वे प्रमाणं नास्ति आदिपदेन वारवन्तीयं रेवती विशिष्ट वारवन्तीयं परामर्श्यते इत्यत्र प्रमाणं नास्ति अतः तदपेक्षया लघुभूत कर्मांतर विधानमेव ज्यायः कथम् इदानीं कर्मान्तरमे विधीयते इति स्वसिद्धान्तं वदति तथा हि अत्र अयं निकायी भवति तत्र षट् निकायिनः वर्तन्ते तत्र निकायिनां परस्परं प्रकृतिविकृतिभावः वर्तते तत्र
अग्निष्टुद्याग विकारः अयम् त्रिवृत् अग्निष्टुत् अग्निष्टोमः इति वाक्यमस्ति। तेन वाक्येन विहितः अग्निष्टुद्यागः। सः यागः तत्पूर्वतन चतुष्टोम अग्निष्टुत् विकारः। एवञ्च वारवन्तीयम् अतिदेश परंपरया प्राप्तम्। अतिदेश परंपरया वारवन्तीयम् प्राप्तम्। चतुष्टोम अग्निष्टोमः इति कश्चित्, चतुष्टोम अग्निष्टुत् कश्चित्, तस्य विकारः त्रिवृद् अग्निष्टुत् अग्निष्टोमः। अयम् अग्निष्टुत् चतुष्टोम अग्निष्टुत् विकारः। अस्य विकारः अयम् यागः। रेवती वाक्य उक्तः यागः तत्र वारवन्तीयम् ततः प्राप्तम्। तर्हि किम् अत्र रेवती न प्राप्ता? रेवती विशिष्ट स्तोत्र भावना। वारवन्तीयम् तु प्राप्तमेव अनुद्यते। रेवती विशिष्ट स्तोत्र भावनोत्तर कालता विशिष्ट यागान्तर भावनैव फलोद्देशेन विधीयते। फलोद्देशेन विधीयते। षष्ठ्यन्त एतत् शब्दः प्रकृति विकार भाव अनुवादकः। एतस्यैव रेवतीषु वारवन्तीयम् अग्निष्टोम सामकृत्वा इत्यस्ति। एतस्यैव इति षष्ठ्यन्त एतत् शब्दः वर्तते। सः एतस्यैव इति कथनेन किं बोधयति? प्रकृति विकार भावं बोधयति। नाम प्रकृति एतस्यैव इत्युक्तौ प्रकृति विकार भावापन्नस्य इति। एतेन यजेत इत्यत्र एतत् शब्दः प्रस्तोष्यमाण कर्मवचनः। नाम कर्मान्तरम् अन्यत् कर्म। एतेन यजेत तथा च किं भवति? रेवती विशिष्ट अग्निष्टोम स्तोत्र भावना। यतः वारवन्तीयम् प्राप्तम्, रेवती न प्राप्ता। रेवती वैशिष्ट्यम् अग्निष्टोम स्तोत्रे न प्राप्तम्। अग्निष्टोम स्तोत्रमपि प्राप्तमेव अधिदेशात्। रेवती विशिष्ट अग्निष्टोम स्तोत्र भावनोत्तर कालिका यागांतर भावना। यागांतर भावना अर्थ कश्चित् प्रश्नः। एतेन इत्युक्तौ प्रस्तोष्यमाण कर्म उच्यते। एतेन इत्यनेन प्रस्तोष्यमाण कर्म उच्यते। अत्र कश्चित् प्रश्नः रेवती विशिष्ट अग्निष्टोम स्तोत्र भावनोत्तर कालत्वम् इत्युच्यते किल? अनेन किं लभ्यते इति चेत् अयम् प्रयोगान्वयी गुणः। अयम् प्रयोगान्वयी गुणः। कालः कर्ता इत्यादिः प्रयोगान्वयी गुणः। प्रयोगेव अन्वेति। पौर्णमास्यां यजेत इत्युक्तौ पौर्णमासिकाले यागः कर्तव्यः। प्रयोगे अयं कालः आगच्छति। तो प्रयोगान्वयी गुणः ज्ञायते वा? गुणः द्विविधः वर्तते। प्रयोगान्वयी गुणः, कर्मान्वयी गुणः, कर्मस्वरूपान्वयी गुणः। कर्मस्वरूपान्वयी गुणः विनियोग विधिना उच्यते। दध्ना जुहोति, बुरिहीन प्रोक्षति। तत्र कर्मस्वरूपान्वयी गुणः। प्रयोगान्वयी गुणः नाम कर्मस्वरूपे निष्पन्ने। कर्मस्वरूपे निष्पन्ने कथं प्रयोगकार्यः इत्यत्र केचित् गुणान् अन्वीयन्ते। ते गुणाः प्रयोगान्वयी गुणाः।
उत्तरकाललक्षणात् गुणश्च प्रयोगान्वयित्वात् यद्यपि तद्भेदमेव आपादये प्रयोगभेदम् आपादयति तत्र पूर्वपक्षी पृच्छति प्रयोगभेदमेव आपादयति कर्मभेदं नापादयति इति शङ्का तत्र उदाहरणम् अवेष्टिवत् इति अवेष्टिसंज्ञकाः पञ्च यागाः वर्तन्ते यदि ब्राह्मणो यजेत इत्यारभ्य यदि शब्दयुक्ताः पञ्च यागाः वर्तन्ते राजसूये अवेष्टिसंज्ञकाः तत्र इष्टयः सन्ति अवेष्टिसंज्ञकाः इष्टयः पञ्च भवन्ति एताः इष्टयः राजसूयान्तर्गताः तेषां विषये तत्र विचारः कृतः यदि ब्राह्मणो यजेत यदि क्षत्रियः यदि राजन्यः यदि वैश्यः इति वाक्यैः तत्र वाक्यैः अवेष्टिसंज्ञकाः इष्टयः उक्ताः तासाम् इष्टीनां पृथक् प्रयोगत्वं तत्र सिद्धान्तितम् कः आशयः इति चेत् यदि ब्राह्मणः यदि राजन्यः इति कर्तृरूपनिमित्तं तत्र उक्तम् ब्राह्मणकर्तृकत्वे निमित्ते मध्ये इयम् आहुतिः कर्तव्या एवं राजन्यकर्तृकत्वे निमित्ते इयम् आहुतिः मध्ये निधाय आहुतिः कर्तव्या इत्यादिकम् अस्ति तत्र प्रयोगान्वयिगुणः कर्ता इति कृत्वा तत्र प्रयोगभेदः एव सम्भवति इत्युक्तम् तद्वत् अत्रापि प्रयोगान्वयिगुणः भावनोत्तरकालत्वम् अस्ति इति कृत्वा प्रयोगभेदः किल लभ्येत कर्मभेदः कथं लभ्येत इति तत्र यथा प्रयोगान्तरत्वम् उक्तमस्ति तद्वत् अत्रापि प्रयोगान्तरत्वमेव लभ्येत इति तथापि कालः अत्र सम्भवत् प्राप्तिकः वाक्यभेदपरिहारार्थं विधेयः भवति चेदपि तात्पर्यगत्या यागे परम्परासम्बन्धेन विधेयस्य रेवत्याख्यस्य गुणस्य उत्पत्त्यन्वयित्वा कर्मभेदबोधकत्व अविघातः एवं वदति सत्यं रेवती विशिष्ट अग्निष्टोमस्तोत्र भावनोत्तरकालत्वम् इत्यस्ति अत्र कालस्तु सम्भवत् प्राप्तिकः कालस्तु लभ्यते एव तथापि कालस्तु यद्यपि सम्भवत् प्राप्तिकः नाम कालस्तु सर्वदा सम्भवत् प्राप्तिकः एव तस्मिन् काले कश्चित् कुर्यादेव तथापि कालविशेषणभूतं भवति अग्निष्टोमस्तोत्र भावनाख्यं वस्तु अग्निष्टोमस्तोत्र भावनोत्तरकालत्वम् इत्यस्ति कालः यद्यपि सम्भवत् प्राप्तिकः अग्निष्टोमस्तोत्र भावना विशिष्टकालस्य विधानं तु न भवति